श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। चतुर्थः सर्गः। चतुर्थः सर्गः। लङ्कापुरी प्रवेशः। लङ्कापुरी प्रवेशः। स निर्जित्य पुरीं श्रेष्ठां। स निर्जित्य पुरीं श्रेष्ठां। लङ्कां तां कामरूपिणीम्। लङ्कां तां कामरूपिणीं। स निर्जित्य पुरीं श्रेष्ठां। स निर्जित्य पुरीं श्रेष्ठां। लङ्कां तां कामरूपिणीम्। लङ्कां तां कामरूपिणीं। विक्रमेण महातेजा। विक्रमेण महातेजा। हनुमान् कपिसत्तमः। हनुमान् कपिसत्तमः। विक्रमेण महातेजा। विक्रमेण महातेजा। हनुमान् कपिसत्तमः। हनुमान् कपिसत्तमः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः। अद्वारेण महाबाहुः। अद्वारेण महाबाहुः। प्राकारम् अभिपुप्लुवे। प्राकारम् अभिपुप्लवे। अद्वारेण महाबाहुः। अद्वारेण महाबाहुः। प्राकारम् अभिपुप्लुवे। प्राकारम् अभिपुप्लुवे। निशिलङ्का महासत्त्वः। निशिलङ्का महासत्त्वः। विवेश कपिकुञ्जरः। विवेश कपिकुञ्जरः। निशिलङ्का महासत्त्वः। निशिलङ्का महासत्त्वः। विवेश कपिकुञ्जरः। विवेश कपिकुञ्जरः। अद्वारेण महाबाहुः प्राकारम् अभिपुप्लुवे निशिलङ्का महासत्त्वः विवेश कपिकुञ्जरः। प्रविश्य नगरीं लङ्कां। प्रविश्य नगरीं लङ्कां। कपिराजहितङ्करः। कपिराजहितङ्करः। प्रविश्य नगरीं लङ्कां। प्रविश्य नगरीं लङ्कां। कपिराजहितङ्करः। कपिराजहितङ्करः। चक्रेथ पादं सव्यं च। चक्रेत पादं सव्यं च। शत्रूणां सतु मूर्धनि। शत्रूणां सतु मूर्धनि। चक्रेथ पादं सव्यं च। चक्रेत पादं सव्यं च। शत्रूणां सतु मूर्धनि। शत्रूणां सतु मूर्धनि। प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेत पादं सव्यं च शत्रूणां सतु मूर्धनि। प्रविष्टसत्त्वसम्पन्नः। प्रविष्टसत्त्वसम्पन्नः। निशायां मारुतात्मजः। निशायां मारुतात्मजः। प्रविष्टसत्त्वसम्पन्नः। प्रविष्टसत्त्वसम्पन्नः। निशायां मारुतात्मजः। निशायां मारुतात्मजः। स महापथमास्थाय। स महापदमास्ताय। मुक्तपुष्पविराजितम्। मुक्तपुष्पविराजितम्। स महापथमास्थाय। स महापदमास्ताय। मुक्तपुष्पविराजितम्। मुक्तपुष्पविराजितम्। प्रविष्टसत्त्वसम्पन्नः निशायां मारुतात्मजः स महापदमास्ताय मुक्तपुष्पविराजितम्। ततस्तु तां पुरीं लङ्कां। ततस्तु तां पुरीं लङ्कां। रम्याम् अभिययौ कपिः। रम्याम् अभिययौ कपिः। ततस्तु तां पुरीं लङ्कां। ततस्तु तां पुरीं लङ्कां। रम्याम् अभिययौ कपिः। रम्याम् अभिययौ कपिः। हसितोत्कृष्टनिनदैः। हसितोत्कृष्टनिनदैः। तूर्यघोषपुरःसरैः। तूर्यघोषपुरःसरैः। हसितोत्कृष्टनिनदैः। हसितोत्कृष्टनिनदैः। तूर्यघोषपुरःसरैः। तूर्यघोषपुरःसरैः। ततस्तु तां पुरीं लङ्कां रम्याम् अभिययौ कपिः। हसितोत्कृष्टनिनदैः तूर्यघोषपुरःसरैः वज्राङ्कुशनिकाशैश्च वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः वज्रजालविभूषितैः वज्राङ्कुशनिकाशैश्च वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः वज्रजालविभूषितैः गृहमुख्यैः पुरी रम्या गृहमुख्यैः पुरी रम्या बभासे द्यौरिवाम्बुधैः बभासे गौरिवाम्बुदैः गृहमुख्यैः पुरी रम्या गृहमुख्यैः पुरी रम्या बभासे द्यौरिवाम्बुदैः बभासे गौरिवाम्बुदैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमुख्यैः पुरी रम्या बभासे गौरिवाम्बुदैः प्रजज्वाल तदा लङ्का प्रजज्वाल तदालङ्का रक्षो गणगृहैः शुभैः रक्षो गणगृहैः शुभैः प्रजज्वाल तदा लङ्का प्रजज्वाल तदालङ्का रक्षो गणगृहैः शुभैः रक्षो गणगृहैः शुभैः सीताभ्रसदृशैश्चित्रैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः पद्मस्वस्तिकसंस्थितैः सीताभ्रसदृशैश्चित्रैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः पद्मस्वस्तिकसंस्थितैः प्रजज्वाल तदालङ्का रक्षो गणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि वर्धमानगृहैश्चापि सर्वतः सुविभूषिता सर्वतः सुविभूषिता वर्धमानगृहैश्चापि वर्धमानगृहैश्चापि सर्वतः सुविभूषिता सर्वतः सुविभूषिता तां चित्रमाल्याभरणां तां चित्रमाल्याभरणां कपिराजहितङ्करः कविराजहितङ्करः तां चित्रमाल्याभरणां तां चित्रमाल्याभरणां कपिराजहितङ्करः कविराजहितङ्करः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता तां चित्रमाल्याभरणां कविराजहितङ्करः राघवार्थं चरन् श्रीमान् राघवार्तं चरन् श्रीमान् ददर्श च ननन्द च ददर्श च ननन्द च राघवार्थं चरन् श्रीमान् राघवार्तं चरन् श्रीमान् ददर्श च ननन्द च ददर्श च ननन्द च भवनाद् भवनं गच्छन् भवनाद् भवनं गच्छन् ददर्श पवनात्मजः ददर्श पवनात्मजः भवनाद् भवनं गच्छन् भवनाद् भवनं गच्छन् ददर्श पवनात्मजः ददर्श पवनात्मजः राघवार्तं चरन् श्रीमान् ददर्श च ननन्द च भवनाद् भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि विविधाकृतिरूपाणि भवनानि ततस्ततः भवनानि ततस्ततः विविधाकृतिरूपाणि विविधाकृतिरूपाणि भवनानि ततस्ततः भवनानि ततस्ततः शुश्रावमधुरं गीतम् शुश्रावमधुरं गीतम् त्रिस्थानस्वरभूषितम् त्रिस्थानस्वरभूषितम् शुश्रावमधुरं गीतम् शुश्रावमधुरं गीतम् त्रिस्थानस्वरभूषितम् त्रिस्थानस्वरभूषितम् विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावमधुरं गीतम् त्रिस्थानस्वरभूषितम् स्त्रीणां मदसमृद्धानां स्त्रीणामलसमृद्धानां दिवि चापि। चाप्सरसामिव। दिवि चाप्सरसामिव। स्त्रीणां मदसमृद्धानां। स्त्रीणां मदसमृद्धानां। दिवि चाप्सरसामिव। दिवि चाप्सरसामिव। शुश्रावकाञ्चीनिनदम्। शुश्रावकाञ्चीनिनदम्। नूपुराणां च निःस्वनम्। नूपुराणां च निःस्वनम्। शुश्रावकाञ्चीनिनदम्। शुश्रावकाञ्चीनिनदम्। नूपुराणां च निःस्वनम्। नूपुराणां च निःस्वनम्। स्त्रीणां मदसमृद्धानां दिवि चाप्सरसामिव। शुश्रावकाञ्चीनिनदम् नूपुराणां च निःस्वनम्। सोपाननिनदांश्चैव। सोपाननिनदांश्चैव। भवनेषु महात्मनां। भवनेषु महात्मनां। सोपाननिनदांश्चैव। सोपाननिनदांश्चैव। भवनेषु महात्मनां। भवनेषु महात्मनाम्। आस्फोटितनिनादांश्च। आस्फोटितनिनादांश्च। श्वेलितांश्च ततस्ततः। श्वेलितांश्च ततस्ततः। आस्फोटितनिनादांश्च। आस्फोटितनिनादांश्च। श्वेलितांश्च ततस्ततः। श्वेलितांश्च ततस्ततः। सोपाननिनदांश्चैव भवनेषु महात्मनाम्। आस्फोटितनिनादांश्च श्वेलितांश्च ततस्ततः। शुश्रावजपतां तत्र। शुश्रावजपतां तत्र। मन्त्रान् रक्षो गृहेषु वै। मन्त्रान् रक्षो गृहेषु वै। शुश्रावजपतां तत्र। शुश्रावजपतां तत्र। मन्त्रान् रक्षो गृहेषु वै। मन्त्रान् रक्षो गृहेषु वै। स्वाध्यायनिरतांश्चैव। स्वाध्यायनिरतांश्चैव। यातु धानान् ददर्श सः। यातु दानान् ददर्श सः। स्वाध्यायनिरतांश्चैव। स्वाध्यायनिरतांश्चैव। यातु धानान् ददर्श सः। यातु दानान् ददर्श सः। शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै। स्वाध्यायनिरतांश्चैव यातु दानान् ददर्श सः। रावणस्तव संयुक्तान्। रावणस्तव संयुक्तान्। गर्जतो राक्षसानपि। गर्जतो राक्षसानपि। रावणस्तव संयुक्तान्। रावणस्तव संयुक्तान्। गर्जतो राक्षसानपि। गर्जतो राक्षसानपि। राजमार्गं समावृत्य। राजमार्गं समावृत्य। स्थितं रक्षो बलं महत्। स्थितं रक्षो बलं महत्। राजमार्गं समावृत्य। राजमार्गं समावृत्य। स्थितं रक्षो बलं महत्। स्थितं रक्षो बलं महत्। रावणस्तव संयुक्तान् गर्जतो राक्षसानपि। राजमार्गं समावृत्य स्थितं रक्षो बलं महत्। ददर्श मध्यमे गुल्मे। ददर्श मध्यमे गुल्मे। राक्षसस्य चरान् बहून्। राक्षसस्य चरान् बहून्। ददर्श मध्यमे गुल्मे। ददर्श मध्यमे गुल्मे। राक्षसस्य चरान् बहून्। राक्षसस्य चरान् बहून्। दीक्षितान् जटिलान् मुण्डान्। दीक्षितान् जटिलान् मुण्डान्। गोजिनां परवाससः। गोजिनां परवाससः। दीक्षितान् जटिलान् मुण्डान्। दीक्षितान् जटिलान् मुण्डान्। गोजिनां परवाससः। गोजिनां परवाससः। ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून्। दीक्षितान् जटिलान् मुण्डान् गोजिनां परवाससः। दर्भमुष्टिप्रहरणान्। दर्भमुष्टिप्रहरणान्। अग्निकुण्डायुधांस्तथा। अग्निकुण्डायुधांस्तथा। दर्भमुष्टिप्रहरणान्। दर्भमुष्टिप्रहरणान्। अग्निकुण्डायुधांस्तथा। अग्निकुण्डायुधांस्तथा। कूटमुद्गरपाणींश्च। कूटमुद्गरपाणींश्च। दण्डायुधधरानपि। दण्डायुधधरानपि। कूटमुद्गरपाणींश्च। कूटमुद्गरपाणींश्च। दण्डायुधधरानपि। दण्डायुधधरानपि। दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि। एकाक्षानेककर्णांश्च। एकाक्षानेककर्णांश्च। लम्बोदरपयोधरान्। लम्बोदरपयोधरान्। एकाक्षानेककर्णांश्च। एकाक्षानेककर्णांश्च। लम्बोदरपयोधरान्। लम्बोदरपयोधरान्। करालान् भुग्नवक्त्रांश्च। करालान् भुग्नवक्त्रांश्च। विकटान् वामनांस्तथा। विकटान् वामनांस्तथा। करालान् भुग्नवक्त्रांश्च। करालान् भुग्नवक्त्रांश्च। विकटान् वामनांस्तथा। विकटान् वामनांस्तथा। एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा। धन्विन खड्गिनश्चैव। धन्विनः खड्गिनश्चैव। शतघ्नी मुसलायुधान्। शतघ्नी मुसलायुधान्। धन्विन खड्गिनश्चैव। धन्विनः खड्गिनश्चैव। शतघ्नी मुसलायुधान्। शतघ्नी मुसलायुधान्। परिघोत्तमहस्तांश्च। परिगोतमहस्तांश्च। विचित्रकवचोज्ज्वलान्। विचित्रकवचोज्ज्वलान्। परिघोत्तमहस्तांश्च। परिगोतमहस्तांश्च। विचित्रकवचोज्ज्वलान्। विचित्रकवचोज्ज्वलान्। धन्विनः खड्गिनश्चैव शतघ्नी मुसलायुधान् परिगोतमहस्तांश्च विचित्रकवचोज्ज्वलान्। नातिस्थूलान् नातिकृशान्। नातिस्थूलानातिकृशान्। नातिदीर्घातिह्रस्वकान्। नातिदीर्घातिह्रस्वकान्। नातिस्थूलान् नातिकृशान्। नातिस्थूलानातिकृशान्। नातिदीर्घातिह्रस्वकान्। नातिदीर्घातिह्रस्वकान्। नातिगौरान् नातिकृष्णान्। नातिगौरान् नातिकृष्णान्। नातिकुब्जान्न वामनान्। नातिकुब्जान्न वामनान्। नातिगौरान् नातिकृष्णान्। नातिगौरान् नातिकृष्णान्। नातिकुब्जान्न वामनान्। नातिकुब्जान्न वामनान्। नातिस्थूलानातिकृशान्। नातिदीर्घातिह्रस्वकान्। नातिगौरानातिकृष्णान्। नातिकुब्जान्न वामनान्। विरूपान् बहुरूपांश्च। विरूपान् बहुरूपांश्च। सुरूपांश्च सुवर्चसः। सुरूपांश्च सुवर्चसः। विरूपान् बहुरूपांश्च। विरूपान् बहुरूपांश्च। सुरूपांश्च सुवर्चसः। सुरूपांश्च सुवर्चसः। पताकाध्वनिजश्चैव। पताकाध्वनिजश्चैव। ददर्श विविधायुधान्। ददर्श विविधायुधान्। पताकाध्वजिनश्चैव। पताकाध्वजिनश्चैव। ददर्श विविधायुधान्। ददर्श विविधायुधान्। विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः। पताकाध्वजिनश्चैव ददर्श विविधायुधान्। शक्तिवृक्षायुधांश्चैव। शक्तिवृक्षायुधांश्चैव। पट्टिशासनिधारिणः। पट्टिशासनिधारिणः। शक्तिवृक्षायुधांश्चैव। शक्तिवृक्षायुधांश्चैव। पट्टिशासनिधारिणः। पट्टिशासनिधारिणः। क्षेपणीपाशहस्तांश्च। क्षेपणीपाशहस्तांश्च। ददर्श स महाकपिः। ददर्श स महाकपिः। क्षेपणीपाशहस्तांश्च। क्षेपणीपाशहस्तांश्च। ददर्श स महाकपिः। ददर्श स महाकपिः। शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः। क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः। स्रग्विणस्त्वनुलिप्तांश्च। सर्पिणस्त्वनुलिप्तांश्च। वराभरणभूषितान्। वराभरणभूषितान्। स्रग्विणस्त्वनुलिप्तांश्च। स्रग्विणस्त्वनुलिप्तांश्च। वराभरणभूषितान्। वराभरणभूषितान्। नानावेशसमायुक्तान्। नानावेशसमायुक्तान्। यथा स्वैरगतान् बहून्। यथा स्वैरगतान् बहून्। नानावेशसमायुक्तान्। नानावेशसमायुक्तान्। यथा स्वैरगतान् बहून्। यथा स्वैरगतान् बहून्। स्रग्विणस्तनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून्। तीक्ष्णशूलधरांश्चैव। तीक्ष्णशूलधरांश्चैव। वज्रिणश्च महाबलान्। वज्रिणश्च महाबलान्। तीक्ष्णशूलधरांश्चैव। तीक्ष्णशूलधरांश्चैव। वज्रिणश्च महाबलान्। वज्रिणश्च महाबलान्। शतसाहस्रमव्यग्रम्। शतसाहस्रमव्यग्रम्। आरक्षं मध्यमं कपिः। आरक्षम् मध्यमम् कपिः। शतसाहस्रमव्यग्रम्। शतसाहस्रमव्यग्रम्। आरक्षं मध्यमं कपिः। आरक्षम् मध्यमम् कपिः। तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रम् आरक्षम् मध्यमम् कपिः। रक्षोऽधिपतिनिर्दिष्टम्। रक्षोऽधिपतिनिर्दिष्टम्। ददर्शान्तः पुराग्रतः। ददर्शान्तपुराकृतः। रक्षोऽधिपतिनिर्दिष्टम्। रक्षोऽधिपतिनिर्दिष्टम्। ददर्शान्तः पुराग्रतः। ददर्शान्तपुराग्रतः। स तदा तद्गृहं दृष्ट्वा। स तदा तद्गृहम् दृष्ट्वा। महाहाटकतोरणम्। महाहाटकतोरणम्। स तदा तद्गृहं दृष्ट्वा। स तदा तद्गृहम् दृष्ट्वा। महाहाटकतोरणम्। महाहाटकतोरणम्। रक्षोऽधिपतिनिर्दिष्टम् ददर्शान्तपुराग्रतः स तदा तद्गृहम् दृष्ट्वा महाहाटकतोरणम्। राक्षसेन्द्रस्य विख्यातम्। राक्षसेन्द्रस्य विख्यातम्। अद्रिमूर्ध्नि प्रतिष्ठितम्। अद्रिमूर्ति प्रतिष्ठितम्। राक्षसेन्द्रस्य विख्यातम्। राक्षसेन्द्रस्य विख्यातम्। अद्रिमूर्ध्नि प्रतिष्ठितम्। अद्रिमूर्ति प्रतिष्ठितम्। पुण्डरीकावतंसाभिः। पुण्डरीकावतंसाभिः। परिकाभिः समावृतम्। परिकाभिः समावृतम्। पुण्डरीकावतंसाभिः। पुण्डरीकावतंसाभिः। परिकाभिः समावृतम्। परिकाभिः समावृतम्। राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ति प्रतिष्ठितम् पुण्डरीकावतंसाभिः परिकाभिः समावृतम्। प्राकारावृतमत्यन्तम्। प्राकारावृतमत्यन्तम्। ददर्श स महाकपिः। ददर्श स महाकपिः। प्राकारावृतमत्यन्तम्। प्राकारावृतमत्यन्तम्। ददर्श स महाकपिः। ददर्श स महाकपिः। त्रिविष्टपनिभं दिव्यम्। त्रिविष्टपरिभम् दिव्यम्। दिव्यनादविनादितम्। दिव्यनादविनादितम्। त्रिविष्टपनिभं दिव्यम्। त्रिविष्टपरिभम् दिव्यम्। दिव्यनादविनादितम्। दिव्यनादविनादितम्। प्राकारावृतमत्यन्तम् ददर्श स महाकपिः। त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितम्। वाजिहेषितसङ्घुष्टं वाजिहेषितसङ्गुष्टम् नादितं भूषणैस्तथा। नादितं भूषणैस्तथा। वाजिहेषितसङ्घुष्टं वाजिहेषितसङ्गुष्टम् नादितं भूषणैस्तथा। नादितं भूषणैस्तथा। रथैर्यानैर्विमानैश्च रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः। तथा गजहयैः शुभैः। रथैर्यानैर्विमानैश्च रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः। तथा गजहयैः शुभैः। वाजिहेषितसङ्गुष्टम् नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा गजहयैः शुभैः। वारणैश्च चतुर्दन्तैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः। श्वेताभ्रनिचयोपमैः। वारणैश्च चतुर्दन्तैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः। श्वेताभ्रनिचयोपमैः। भूषितं रुचिरद्वारं भूषितं रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः। मत्तैश्च मृगपक्षिभिः। भूषितं रुचिरद्वारं भूषितं रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः। मत्तैश्च मृगपक्षिभिः। वारणैश्च चतुर्दन्तैः श्वेताभ्रणिचयोपमैः। भूषितं रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः। रक्षितं सुमहावीर्यैः रक्षितं सुमहावीर्यैः यातु धानैः सहस्रशः। यातु दानैः सहस्रशः। रक्षितं सुमहावीर्यैः रक्षितं सुमहावीर्यैः यातु धानैः सहस्रशः। यातु दानैः सहस्रशः। राक्षसाधिपतैर्गुप्तम् राक्षसाधिपतेर्गुप्तम् आविवेश गृहं कपिः। आविवेश गृहं कपिः। राक्षसाधिपतेर्गुप्तम् राक्षसाधिपतेर्गुप्तम् आविवेश गृहं कपिः। आविवेश गृहं कपिः। रक्षितं सुमहावीर्यैः यातु दानैः सहस्रशः। राक्षसाधिपतेर्गुप्तम् आविवेश गृहं कपिः। स हेमजाम्बूनदचक्रवालम् स हेमजाम्बूनदचक्रवालम् महार्हमुक्तामणिभूषितान्तम् महारमुक्तामणिभूषितान्तम् स हेमजाम्बूनदचक्रवालम् स हेमजाम्बूनदचक्रवालम् महार्हमुक्तामणिभूषितान्तम् महारमुक्तामणिभूषितान्तम् पराध्यकालागरुचन्दनाक्तम् पराद्यकालागरुचन्दनाक्तम् स रावणान्तःपुरमाविवेश स रावणान्तःपुरमाविवेश पराध्यकालागरुचन्दनाक्तम् पराद्यकालागरुचन्दनाक्तम् स रावणान्तःपुरमाविवेश स रावणान्तःपुरमाविवेश। स हेमजाम्बूनदचक्रवालम् महानमुक्तामणिभूषितान्तम् पराद्यकालागरुचन्दनाक्तम् स रावणान्तःपुरमाविवेश। इत्यार्षे इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये वाल्मीकीये आदिकाव्ये आदिकाव्ये चतुर्विंशति सहस्रिकायां चतुर्विंशति सहस्रिकायां संहितायां संहितायां सुन्दरकाण्डे सुन्दरकाण्डे लङ्कापुरी प्रवेशो नाम लङ्कापुरी प्रवेशो नाम चतुर्थः सर्गः। चतुर्थः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणम्। जय जय राम राम।